समस्तैः संसेव्य सततमपि कामाक्षि विभूतैः स्तुतो गन्धर्वस्त्रीसुललितविभञ्ची कलरवैः भवत्या पिन्दानो भवगिरिकुलं जृम्भिततमो बलद्रोही मादच्चरणबुरुहुतो विजयते वसन्तं भक्तानाम् अभिमनसि नित्यं परिलसत् गणच्छाया पूर्णं सुसिमभि नृणां तापसमनं न केन्दुज्योत्स्नाभिः शिशिरमभिबत्मोदयकरं नमाम कामाक्ष्याः शरणमधिगाचर्यकरणं कवीन्द्राणां नानापनिधिगुण चित्रीकृतवसः प्रबन्धव्यापारप्रकटनकला कौशलनिधिः अधगुर्वन्नब्जं सनगभृगुमुख्यैर्मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्टि विजयते भवत्या कामाक्षी स्फुरितपदबङ्केर्हभुवां परागानां पूरै परिहृतकलङ्गव्यधिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुषि प्रसन्ने निश्चेसं प्रतिबलदि विश्वं गिरिसुते दवत्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी त्वितयमभियुक्तं परिभवे वितेसे वासो वा चरणगमनं वा निजरिभोः गृहीत्वा यादात्म्यं निकमवचसां देशिककृपा कटाक्षार्गज्योदिच्छमिदममता बन्धतमसः यदन्दे कामाक्षी प्रतिदिवसमन्तर्त्रडयितुं द्वितीयं पादाब्जं सुकृतपरिभाकेन सुजनाः जडानामप्यम्ब स्मरणसमये द्वत्सरणयोः भ्रमन्मन्दक्स्मापृत् कुमुहुमिदसिन्धुप्रतिबडाः प्रसन्ना कामाक्षी प्रसवमदरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिभक्त्वापणिदयः वहन्नप्यश्रान्तं मधुरनिनतं हंसकमसौ दमेवादः कर्तुं किमिव यदते गेलिकमने भवश्यैवानन्दं विदततभि कामाक्षि शरणो भवत्यास्तत्रोऽहं भगवति किमेवं वितनुते यदत्यन्तं तां यत् अलसगदिवार्ता स्वभिशिवे तदेतत् कामाक्षी प्रकृतिं मृदु लम्दे पदयुगं किरीटै सङ्घट्टं कथमिव सुरौगस्य शगते मुनेन्द्राणामास्ते मनसि जगतं सूषिनिसते मनोरङ्गे मत्के विबुधजनसम्मोतजननी सराकव्यासङ्कं सरसमृतु सञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीरादे चरणयुगले नर्दकवधूः परिस्फुर्वन्मादग पशुपदिगभर्तं च विषये पराचां हृद्बत्मं परमपणिदीनां च मकुडं भवाक्ये पादोदौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुसितपादोज महिमा प्रसूनै सम्पर्का अमरतरुणे कुन्दलभवैः अभीष्टानां दाना अनिचमभि कामाक्षि नमताम् स्वसङ्गात् गङ्गेलिप्रसवजनहत्वेन च तव त्रितातत्वे वार्तां सुरभिरिदिपादो गिरिसुते महामोगस्देन व्यधिकरभयात् बालयति यो विनिक्षिप्तं स्वस्मिन् मुनिजनमनो रत्नमणिसं सरागस्योत्रे गात्सततमभि कामाक्षिधरसा किमेवं पादोऽसौ किसलय ऋषिं सोरयदिदे सदा स्वादुङ्गारं विषयलहरी सालिगनिकां समास्वाद्य श्रान्तं हृदयसुखबोधं जननिते कृपाजाले बाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्दिन्दाह दव पदयुगि पञ्जरबुडे
दुनानां कामाक्षी स्मरणलवमात्रेण जडिम ज्वरप्रौढिं कूढस्थितिनिगमनैकुञ्जकुहरे अलभ्यं सर्वेषां गति च न लभन्ते सुकृतिनः शिरादन्विष्यन्दः तव चरणसिद्धौषधमिदम् रणन्मञ्जीराभ्यां ललितकमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मदिततिमिराभ्यां नगरुसा निधेयाभ्यां भत्या निजशिरसि कामाक्षि सदतं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुराके राकेन्दु प्रतिनिधिमुखे पर्वतसुदे शिराल्लभ्ये भक्त्या च मदन जनानां परिषद मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षी त्रिपुरहर वामाक्षी रमताम् शिवे संविद्भाषैः शशिचकलसूडप्रियतमे शनैर्गत्या गत्या जितमतगजेन्द्र सुरवरेभे गिरिसुते यदन्ते सन्दस्ते जननि चरणालानयुगले सदा बत्तुं चित्तप्रमदकरियूतं दृढतरम् यशश्रूदे मादः मधुरकवितां भक्ष्मलयते श्रियं दत्ते सित्ते कमपि परिभाकं प्रतयते सतां पासक्रन्दीं चीतिलयति ते किं न गुरुते प्रपन्ने कामाक्ष्याः प्रणितपरिपाडी चरणयोः मणिश्रामाहेन्द्रीं ककूबिवसदां कामभिदसां प्रदत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यतीये सम्पर्के त्रुदर समनरन्द कवयताम् परिभागं दत्ते परिमलवती सूक्तिनलिनी पुरमारारादिः पुरमजयदम्बस्तव सदैः प्रसन्नायां यस्य द्वयितुहिनशैलेन्द्रदनये पदं दत्कामाक्षी स्फुरदुदर्शा कालशमये समायादे मादः मम मनसि पादाब्जयुगले पदत्वन्द्वं मन्दं कदिसुनिवसन्दं हृदि सतां गिरामन्दे प्रान्तं कृतगरहितानां परिपृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इतं यः कामाक्ष्याः चरणनलिनस्तोत्रचदकं जपे नित्यं भक्त्या निखिलजगदाह्लादजनकं स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः शिरं भुक्त्वा बोहन् परिणमति चित्रूपकलया इति पादारविन्दसदकं सम्पूर्णं श्रीमहापेरियवा पोचि पोचि।